राम राम राम। नमः सर्वेभ्यः। नमस्कार। अष्टाध्यायी सर्वेभ्यः स्वागतम्। कक्ष्यां प्रारभामहे। येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुजं भाष्यकारञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। Those who would like to practice, kindly raise your hand. आदौ अभ्यासं कुर्मः। We'll practice 100 to end of pada. त्रिपुरा सुंदरी भगिनी। हरि ओम महोदय। हरि। अनौकर्मणि अन्येष्वपि दृश्यते निष्ठा सुयजोर्ङ्वनिप् जीर्यते रतृन् छन्दसि लिठः कानच् वा वसुश्च भाषायां सद्वस श्रुवः उपेयिवान् अनाश्वान् अनुचानश्च लुङ् अनध्यतने लङ् अभिज्ञावचने लृट् न यदि विभाषा सखांक्षे परोक्षे लिट् विभाषा साकांक्षे परोक्षे लिट् अश्वतोर्लङ् च प्रश्ने हश्वतोर्लङ् च हश्वतोर्लङ् च प्रश्ने चासन्न काले लट्स्मे अपरोक्षे च ननो पृष्ठप्रतिवचने नन्वोर्विभाषा। धन्यवाद महोदय। पद्मावती भगिनी। राम राम राम। ननो पृष्ठ प्रतिवचने नन्वोर्विभाषा पुरी लुङ् चास्मे वर्तमाने लट् शत्रुशान चाव प्रथमा समानाधिकरणे संबोधने लटशत्रुशान चाव प्रथम समानाधिकरणे लटशत्रुशान चाव प्रथमा समानाधिकरणे संबोधने च लक्षणहेत्वो क्रियायाः तौ सत् पुण्यजोक्षानन् ताच्छील्यावयवो वचनशक्तिषु चानश् वयोवचनशक्तिषु चानश्। सम्यक् वा? इङ्धार्यो शत्रुकृच्छ्रिणि सम्यक्। इङ्धार्यो शत्रकृच्छ्रिणि द्विषो मित्रे सुयो यज्ञसंयोगे अर्ह प्रशंसायम् तच्चील तद्धर्म तत्साधुकारिषु तृन् अलङ्कृन् निराकृन् प्रजनोत्पचोत्पतोन्मद रुच्च पत्रप वृधु सहचर इष्णुच्। सम्यक् वा? इष्णुच् वृधु सहचर इष्णुच्। नेष्छन्दसि भुवश्च
ग्लाजिस्तश्चक्ष्णु त्रसि गृधि गृषि क्षिपे क्नुः क्षिपे धन्यवादः कुनु धन्यवादः किञ्चित् कष्टं भवति महोदय प्राक्टिस् करणे चित्रा श्रीकान्त भगिनी नमस्कारः महोदय। नमस्कारः समित्यष्टाभ्यो गिनुन् सम्पृचानुरुदान्यमान्यस परिसृज परिदेवि सञ्ज्वर परीक्षिप परिरट परिवद परिदह परिमुख दुष द्विषद्रुह दुह युजा क्रीड विविच त्यज रज भज अतिचरापचरामुषाभ्यानश्च वौकशलस मुषाभ्याहनश्च विविच त्यज रज भजाति अतिचरापचरामुषाभ्याहनश्च वौकशलसकत्थसंस्रम्भः अपेच लशः प्रेलपसृद्रुमथवदवसः निन्दहिंस क्लिशखाद विनाश परीक्षिप परिरट परिवादि व्याभाषासूयो वुय देवि कृशोश्चोपसर्गे चलन शब्दार्थादकर्मकाद्युच अनुदाते तश्च हलादेः जुचङ्क्रं यदन्द्रं यतृगृधि जुचङ्क्रं यदन्द्रं यतृगृधि ज्वल शुच लशपतपदः कृदमण्डार्थेभ्यश्च न यः सूददीपदीक्षश्च लशपतपदस्ताभूवृषहनकमगमश्रुभ्य उकञ् जल्पभिक्षकुट्टलुण्टवृङः शाकन प्रजोरिणिः जिदृक्षि विश्वीन् वमा तत्र पास् करणीयं जिदृक्षि विश्वीन् वमाव्यथाभ्यम परिभू सम्यक् न आगच्छति जिदृक्षि विश्रीन् वमाभ्यथाभ्यम परिभू प्रसूभ्यश्च परिभू जिदृक्षि विश्रीन् वमाव्यथाभ्यम परिभू प्रसूभ्यश्च स्पृहि गृहि पति दयि निद्रा तन्द्रा श्रद्धाभ्य आलुच दादेत्सि सदसदोरुः सृगस्यदः मरच सुघस्य धन्यवादः नेक्स्ट सुब्बलक्ष्मी भगिनी नमस्कारः आचार्य नमस्कारः 161 खलु भञ्जभासमिदो घुरच् विधिभिदिच्छिदे कुरच् इण्णशिजस्सर्थिभ्यः क्वरप् गत्वरश्च जागुरूकः यजजपदशाम्यङ्गः नमिकम्पि स्मय जसकमहिंसदीपोरः सनाशंसभिक्षवुः विन्दुरिच्छुः क्याच्छन्दसि आद्रुगमहन जनः किकिनौ लिट् च स्वपितृशोर्न जिङ् वा महोदय तत्र
स्वपितृशर्न जिञ् श्रुवन्द्योरारुः भियः कृक्लकुनौ स्तेषभासपिसकसो क्षम्यतां भियः कृक्लुकनौ स्थेषभासपिसकसो वरच् यश्च यङः एकनिमिषं महोदय भ्राजभासधुर्विद्युतोर्जिप्रूजुग्रावस्तुवः विप अन्येभ्योऽपि दृश्यते भुवः संज्ञान्तरयोः विप्रसंभ्योड् वसंज्ञायां धः कर्मणिष्ट्रन् दाम्नीशस तत्र दः कर्मणि इति वक्तुं शक्यते अस्तु दः कर्मणिष्ट्रन् दाम्नीशशयु युजस्तु तुदसि सिच मिह पत दश नः करणे हलसूकरयोः पुवः अर्तिलूधूसूखन सहचर इत्रः पुवश्चर्षिदे क्षम्यतां पुवः संज्ञायां एकनिमिषम् कर्तरिचर्षिदेवतयोः नीतः मतिबुद्धिपूजार्थेभ्यश्च कर्मणि दिवाभूः सर्वसत्सु बहुलम् अन्येष्वपि नन्वोः शमिति भञ्जभासद्दः कर्मण्यष्टौ इति पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः धन्यवादः महोदय धन्यवादः हेमावती शंकर भगिनी हेलो आम् for 101 yes धन्यवादः अन्येष्वपि दृश्यते निष्ठा सुयजोर्वनिप् जीर्यते रतृन् छन्दसि लिट् लिठः खानज्वा क्वसुश्च भाषायां सदभसः श्रुवः उपेयिवाननाश्वाननूचानश्च लुङ् अनद्यतने लङ् अभिज्ञावचने लृट् न यदि विभाषा साकाङ्क्षे परोक्षे लिट् स्क्रोल् करोति वा महोदय परोक्षे लिट् हशश्वतोर्लङ् च प्रश्ने चासन्नकाले लट् स्मे अपरोक्षे च ननौ पृष्ठप्रतिवचने विंशत्यो धन्यवादः अनुराधा भगिनी नमस्कारः नन्वोर्विभाषा पुरीलुङ् चास्मे वर्तमाने लट् लटः शत्रुशान चाव प्रथमा समानाधिकरणे संबोधने च लक्षणहेत्वो क्रियायाः तौ सत् पुंयजोः शानन् ताच्छील्यवयो वचन शक्तिषु चानश् इंधार्यो शत्रकृच्छृणि द्विषो मित्रे सुयो यज्ञ संयोगे अर्ह प्रशंसायाम् आक्ष्वेस्तच्छील तद्धर्म तत्साधुकारिषु तृन् अलङ्कृय निराङ्कृय प्रजनोत्पचोत्पतोन् मदरुच्च पत्रपवृतु वृधु सहचर इष्णुच नेश्छन्दसि भुवश्च ग्लाजिस्थश्च क्ष्णुः त्रसि गृधि धृषि क्षिपेः क्नुः शमित्यष्टा धन्यवाद गीता कृष्णमूर्ति भगिनी कुतः महोदय 141 ओके श्री गुरुभ्यो नमः शमित्यष्टाभ्यो घिणुन् संपृच् अनुरुद्ध आङ्क्यम
आङ्ग्यसा परिसृप संसृज परिदेवि सज्वर संज्वरः किल भवानि संज्वर परि संज्वर परिक्षिप परिरिट परिवद परिदह परिमुह दुष दिशु दिश दृह दुह युज आक्रीड विविच त्यज रज भज अतिचर अपचर आमुष अभ्याहन च सम्यक् वा वौ कशलस वौ कशलस कथल स्रम्भः अपेचलशः प्रेलपसृदृमथवदवसः निन्दहिंसक्लिश खाद विनाश परिक्षिप परिरट परिवादिभ्या व्याभाष व्याभाष असूय देवि कृशो च उपसर्गे चलन शब्दार्थ कर्मकाधिच अनुदात्तेत च हलादेः जुचक्रम्य दन्द्रम्य सृगृधि ज्वल शुच लश पदः पदः कृद महोदय एकः संशयः अस्ति महोदय किञ्चित् उपरि करोतु कृपया because there is one where there is in the actual version it is ma, but when you split it up you put it as pa. Why is that, Mahoday? If you just scroll it up, then I can locate it. No, not here. No, that's a long one actually. It comes as sum in the original, but when you split it up, it becomes per. That is sorry. I think somewhere dam dap. I think so. दाम्नि सूत्रम् अस्ति खलु महोदय तत्र दाप्नि इति स्प्लिट् भवते तत्र सुदाम्नि इति सन्धिः तावदेव सन्धि is occurring there when you tell together it is sandhi. Okay, Tasmin sutre महोदय 182 अस्ति महोदय तत्र दाम्नि शश तत्र दाप्नि इति अत्र दाम्नि शशयुयुजस्तु तदेव वा गीता भगिनी अस्तु दाम्नि is where there is a sandhi kila. Yes, that's it. And sandhi is occurring. So how does damni become a sandhi occurring? This thing dam what sandhi is that, Mahoday? Anunasika sandhi. Damni dapni I don't मकारस्य वर्गे मकारः अस्ति खलु asti. Okay, let me not analyze it, disturb the class now. Okay, I'll look into it. Thank you. It is Anunasika sandhi. You can look for the rules. I'll do that. No, I had a doubt about this, so dhanyawad. And one more thing is, we are finding it so difficult to even repeat it and practice it. How did Panini manage to do all this more? Actually, it is very simple if you practice. Say if you recite for 10 times or 20 times, after that it is easy. For the first few times, you find it difficult. No, I'm not finding it difficult. I'm finding it interesting. But what I'm wondering is, how did Panini manage to do it? Yes, that is the wonder. They could focus better, Bhagini. They didn't have smartphones and all these distractions. And that was the language, right? That was the language. Then we are learning it as a new language. So there is a difference. Correct. I'm enjoying it also, right?
but I'm amazed at the way how he went on to do it. That's it. So, धन्यवादः. सुब्राव महोदय. Namaskara Mahodaya. Namaskara. From 141, 151. 151. Okay, sir. Krodha mandardebhyascha nayaha soda deepa dekshascha lashapata padastabhu vrushahana kama gama srubhya ukai jalpa bhiksha kutta lunta vrungshakan prajorinihi jedrutshi jedrutshi visrin mama vyathabhya maparibhu prasubhyascha spruhi gruhi pati dayi nidra tandra sradhrabhya aluchu dadhet shisha dasado ruhu srugasyadak marachu banja bhasamido gurachu vidhi vidichdeh kurachu yennashi jashirtibhyak parapu Yennashi jashirtibhyak. It is not nashi. Yennashji. Yennasji. Okay, sir. Yennasji satyebhyak parapu gatvarascha jagurokaha yaja japa dasham yangaha nami kampismyeja sakamahim sadipo raha sanashamsa bhikshavuhu vindurichuhu kyachandasi adrugamahana janakkikinau litcha. Alam महोदय. धन्यवादः. Okay, sir. Namaskaram. Thank you. नमस्कारः. जानकी राजाराम भगिनी. नमस्ते महोदय. नमस्कारः. आदृगमहन जनः किकिनौलिच्च स्वपितृशोर्जनजिङ् श्रुर्वन्द्योरारुः बियः क्रक्लुकणौ स्तेशभासपिसकसो वरच यश्च यङः भ्राजभास दुर्विद्युतोर्जिपृजृग्रावस्तुवः क्विप अन्येभ्योऽपि दृश्यते भुवः संज्ञान्तरयोः विप्रसंभ्यो द्वसंज्ञायां दः कर्मणि ष्ठ्रन् धाम्नीशसयुयुजस्तु तुदसीसि च मिह पतदशनः करणे हलस्सुकरयोः पुबः अर्तिलूधूसु खनसः चर इत्रः पुवः संज्ञायां कर्तरि चर्षि देवतयोः नीतः इक्तः मतिबुद्धि पूजार्तेभ्यश्च कर्मणि दिवापु सर्वसत्सु बहुलमन्येष्वपि नन्वोष्यमिति वञ्झमासदः कर्मण्यष्टौ इति पाणिनीयसूत्रपाठे तृतीयाध्यायस्य द्वितीयः पादः. धन्यवादः महोदय. महोदय तत् प्रथमाध्यायस्य अवशिष्टानि सन्ति सूत्राणि. यदा सौख्यं यदा समयं भवान् पृच्छतु. नागतम्. No महोदय. Yes महोदय. No. प्रथम पादस्य 100 आरभ्य मया वक्तव्यमस्ति. तद् यथा समयं भवान् पृच्छतु महोदय. यथा समयं भवान् टैम् ददाति चेत् अहं वदामि. फ्रम् 101 to 120. अस्तु महोदय. ज्योत्स्ना भगिनी. राम राम महोदय. धन्यवादः.
अनौकर्मणि अन्येष्वपि दृश्यते निष्ठा सुयुजोर् कीदृशं वदामि? सुयजोर् अनन्तरं मणिप् सुयजोर्वणिप् तावत् सुयजोर्वणिप् जीर्यतेरतृन् छन्दसि लिटः कानज्वा वसुश्च भाषायां सदवसश्रुवः उपेयिवाननाश्वाननूचानश्च लुङ् अनद्यतने लङ् अभिज्ञावचने लृट् न यदि विभाषा साङ्काङ्क्षे परोक्षे लिट् हसश्वतोर्लङ् च प्रश्ने चासन्नकाले लट्स्मि अपरोक्षे च ननौ पृष्ठप्रतिवचने नन्वोर्विभाषा। धन्यवादाः। रामकृष्ण महोदय। रामकृष्ण महोदय। नमस्काराः। नमस्कारः। नन्वोर्विभाषा पुरिलुं चास्मि वर्तमाने लट् लटशत्रुशान चावप्रथमा समानाधिकरणे संबोधने च लक्षणहेत्वोः क्रियायाः तौसत् पूञ्यजोश्यानं ताच्छील्यवयो वचनशक्तिषु चानश् इंधार्योः शत्रकृच्छ्रिणी इंधार्योः शत्रकृच्छ्रिणी द्विषो मित्रे सुयो यज्ञसंयोगे अर्हः प्रशंसायाम् धर्मतत्साधुकारिषु पृन् अलङ्कृन् निराकृन् प्रजनोत्पचोत्पतोन्मदरुच्य पत्रपवृतृ वृतु सहचर इष्णुज नेश्छन्दसि भुवश्च ग्लाजिस्थश्च स्नुः त्रसि गुरुधे धृषि क्षिपेः क्नुः शमित्यष्टाभ्यो घिनुन्। अलम् महोदय, धन्यवादः। लङ्कासूर्या भगिनी। महोदय नमस्ते। नमस्कारः। रसिगृधि दृशि क्षिपे शमित्यष्टाभ्यो घिनुन् सम्पृचानुरुधाङ्ग्यामाड्यस परिसृ संसृज परिदेवी संज्वरा परिक्षिपा परिरटा परिवदा परिदः परिमुह दुष द्विष द्रुह दुह युजाक्रीड विविच त्यज रज भजाति चरापचरा मुषाभ्या हनश्च बहुकशलसत् कथ स्त्रम्भः अपेचलशः प्रेलपस्रुद्रु मधवद वसः निन्दहिंसक्लिशा खादा विनाशा परिक्षिपा परिरटा परिवादी व्याभाषा सूत्रो मृयि देवी कृशोश्चोपसर्गे चलन शब्दार्धाद कर्मकाद्युच्च अनुदात्ते तश्च हलादेः जूचङ्क्रम्य दन्द्रम्य श्रुगुधिज्वल सुचलश पतपदः पृथ
प्रथमाण्डाद्धेभ्यश्च न यः शोधदेपदेक्षश्च लपपतपदपस्ताभूरुष कनकमगमसृभ्य मुक्नि जल्पभिक्षकुट्टलुण्ट भृङ्गः शाकन् त्रिजोरिनिः जीदृक्षी विसृण्वमा यथाभ्यमपरिभू प्रसूभ्यश्च स्पृहि गृहि पतिदयि निद्रा तन्द्रा श्रद्धाभ्य आलुच्छ दाभ्येत् शीर्षदसदो रुः श्रूगस्यध कमरच्छ भञ्जभासमिदो दुरच्छ अलं भगिनि धन्यवादाः सम्पूर्णं भगिनि सम्पूर्णं भगिनि गैलक्सी भगिनि आम् महोदय मम नाम नास्ति किल नास्ति वा महोदय नाम न दृश्यते मोबैल् नाम दृश्यते ओ पुनः इदानीम् आगच्छति महोदय नमस्कारः महोदय नमस्कारः पठामि वा 161 भुञ्जभासमिदो घुरच् विधि चेत् चिदेहे कुरच् नशि जसिदिभ्यः परप् गत्वरश्च जागरूकः एकनिमिषम् यज्जपदशां यङ् नमी कंपिस्मय कंपिस् एकनिमिषं कंपि स्मी जसगमिर् सदीभिः रः सनाशंस एकं भगिनि तत्र नमिकम्पि स्म्यजस कमहिंस दीपोरः नमिकम्पि स्म अजस कम हिंस दीपोरः सनाशंसभिश्च भिक्षुः बिन्दुरिच्छुः क्या छन्दसि आदृगमहन जनः जनकिकिनो लिट् च स्वपितृशो शोर्नजिं श्रुवन्धोरारुः बियकृक्लुखनौ स्तेशाभास पिसकसौ वरच् यच्च यं यच्च यङः प्राजभास विद्युत ऊर्जि कथम् आगच्छति महोदय ऊर्जित वा प्रुजु ग्रावस्तुव क्विप् अन्येभ्योऽपि दृश्यते भुव संज्ञान्तरयोः विपसंप्यो इव संज्ञायां तत्कर्मणि तत्र वा विप्रसंभ्यो संज्ञायां तत्कर्मणि श्रन् दाम्नि शस युयुज एकनिमिषं ताम् ओके ताम्निशस युयुजस्तुतुद जस तुद दसी सिच मिह पद दश नख करणे
हलसूकरयोः पुवः अर्दिलू दूसुकन सकचर इत्रः पुवः संज्ञायां कर्तरी चर्षिदेवतयोः ज्ञति इक्तः ङीतः महोदय ङीतः नीतक्तः मति बुद्धि भूजार्तेभ्य कर्मणि दिवापूः सर्व दृश्यते महोदय लिटिल बिट यस धन्यवादः कर्मणि मम हैंड रैस इदानीं दृश्यते कर्मणि दिवापू सर्व सत्सु बहुलम् अन्येष्वपि नन्वोः शमिति भुञ्जवासं तत्कर्मणि अठौ इति पाणिनीयसूत्रपाठे पाठे तृतीयाध्याये द्वितीयपादः धन्यवादः महोदय अहं प्रयत्नं करोमि महोदय क्षम्यतां चिन्ता धन्यवादः विहान राम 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 सरस्वती विहान महोदय अस्ति पाणिनिपात्राणि कथम् अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः अथ पाणिनीयसूत्रपाठे तृतीयाध्याये तृतीयः पादः उणादयो बहुलम् उणादयो बहुलम् भूतेऽपि दृश्यन्ते भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरा निपातयोर्लट् विभाषा कदा कर्ह्योः किं वृत्ते लिप्सायां लिप्स्यमानसिद्धौ च श्रूयते वा आं श्रूयते लोडर्थलक्षणे च लिङ्चोर्ध्वमौहूर्तिके तुमुन्वुलौ क्रियायां क्रियार्थायां भाववचनाश्च अण्कर्मणि च दृट् शेषे च दृटः सद्वा अनद्यतने लुट् पदरुज विषस्पृशो घञ् सृस्थिरे भावे अकर्तरि चकारके संज्ञायां
अकर्तरि चकारके संज्ञायाम् अकर्तरि चकारके संज्ञायाम् परिमाणाख्यायाम् परिमाणाख्यायाम् सर्वेभ्यः सर्वेभ्यः इङश्च इङश्च उपसर्गेरुवः उपसर्गेरुवः समियुद्रुदुवः समियुद्रुदुवः श्रीणीभुवोनुपसर्गे श्रीणीभुवोनुपसर्गे वौक्षुश्रुवः वौक्षुश्रुवः अवोदोर्नियः अवोदोर्नियः प्रेदुरुस्तुस्रुवः प्रेदृस्तुस्रुवः निरभ्योः पूल्वोः निरभ्योः पूल्वोः उन्योर्ग्रः उन्योर्ग्रः कृधान्ये यज्ञे समिस्तुवः यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे प्रथनेवावशब्दे छन्दो नाम्नि च उदिग्रहः समिमुष्टौ परिण्योः नीनोः द्यूताभ्रेषयोः परिण्योर्नीर्णोर्द्यूताभ्रेषयोः परावनुपात्यय इणः व्युपयोष्येते पर्याये हस्तादाने चेरस्तेये निवासचिति शरीर उपसमाधानेष्वादेश्चकः संघे चानौत्तराधर्ये कर्म व्यतिहारे नच स्त्रियाम् अभिविधौ भाव इनुन् आक्रोशे अवन्योर्ग्रहः आक्रोशेवन्योर्ग्रहः प्रेलिप्सायाम् परौ यज्ञे नौवृधान्ये
उदिश्रयति यौतिपू ध्रुवः उदिश्रयति यौतिपू ध्रुवः उदिश्रयति यौतिपू ध्रुवः विभाषानिरुप्लुवोः विभाषाङ्निरुप्लुवोः विभाषाङ्निरुप्लुवोः अवेग्रहो वर्षप्रतिबन्धे अवेग्रहो वर्षप्रतिबन्धे अवेग्रहो वर्षप्रतिबन्धे प्रेवणिजाम् प्रेवणिजाम् रश्मौ च रश्मौ च वृणोतेराच्छादने वृणोतेराच्छादने पुरौ भुवो वज्ञाने परौ भुवो वज्ञाने परौ भुवो वज्ञाने परौ भुवो वज्ञाने ये रच एरच ऋदोरप हृदोरप ग्राह वृद्रनिश्चिगमश्च ग्रहवृद्रनिश्चिगमश्च उपसर्गेदः उपसर्गेदः नौन च नौण च यधजपोरनुपसर्गे यधजपोरनुपसर्गे स्वनः सोर्वा स्वनः सोर्वा यमः समुपनिविशु च यमः समुपनिविशु च नौगदनदपठस्वनः नौगदनदपठस्वनः क्वणो वीणायाञ्च क्वणो वीणायाञ्च नित्यं पणः परिमाणे नित्यं पणः परिमाणे मदोनुपसर्गे मदोनुपसर्गे प्रमदसम्मदौ हर्षे प्रमदसम्मदौ हर्षे समुदोरजः पशुषु समुदोरजः पशुषु अक्षेषु ग्लहः अक्षेषु ग्लहः प्रजने सर्तेः प्रजने सर्तेः क्वः सम्प्रसारणं च न्यभ्युपविषु न्यभ्युपविषु आनियुद्धे आनियुद्धे निपानमाहावः निपानमाहावः भावेनुपसर्गस्य हनश्च वधः हनश्च वधः मूर्तौ घनः मूर्तौ घनः अन्तर्घनो देशे अन्तर्घनो देशे अगारैकदेशे अगारैकदेशे प्रघणः प्रघाणश्च प्रघणः उद्घनोत्याधानम् अपघनोऽङ्गम् करणेयो विद्रुषु स्तम्भे कच परोघः उपघ्र आश्रये संगोद्धौ गणप्रशंसयोः
संघोद्घौ गणप्रशंसयोः संघोद्घौ गणप्रशंसयोः निघो निमितं निघो निमितं द्वितः त्रिः द्वितः त्रिः त्वितो त्वितोथुच् त्वितोऽथुच यजया च यतविच्छ यजया च यतविच्छ प्रच्छरक्षोणं प्रच्छरक्षोणं स्वपोनन् उपसर्गे घोः किः उपसर्गे घोः किः कर्मण्यधिकरणे च कर्मण्यधिकरणे च स्त्रियाङ्क्तिन् स्थागा पापचो भावे मन्त्रे विशेषपचमन मन्त्रे विशेषपचमन विदभूवीरा उदात्तः विदभूवीरा उदात्तः ऊति यूति जूति साति ऊति यूति जूति हेति कीर्तयश्च हेति कीर्तयश्च व्रजयजोर्भावे क्यप् व्रजयजोर्भावे क्यप् संज्ञायां समजनिषदनिपतमनविद संज्ञायां समजनिषदनिपत मनविद शुंषि भृगिणः मनविदः मनविद शुंषीं भृगिणः क्रियश्च क्रियश्च इच्छा एतावत् पर्यन्तं भवतु। ततः सूत्राणि वयं पश्यामः, तदनन्तरम् अग्रे कुर्मः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। All of you must be wondering that I have taught the sutra quite. I read the whole sutra in the first instance only, because you are all now experts in handling these kind of sutras. If I teach you like a small child now, then it will be this one. We can handle, unless it is a big sutra, we can handle it in 2 parts. That much we have all developed expertise. You have done 4 adhyayas already. And you are coming to this adhyaya. So I thought we will spend more time practicing and straight away going this. If anybody has got any difficulty, please ask this specific sutra I didn't understand, how to tell, we can teach. Thus, once again to that person. Okay. And you will also pay more attention. When I am teaching like this, you will pay more attention also. When Sri Vidya herself is ready to listen, all of us should be able to do it. Okay. Any problems we can highlight in the next class. I will once again, we will be teaching for another 2 classes, the same 100 sutras. By God's grace, the next set also we will be able to complete. 4th pada, we will have to play.
Again, in two stages. All padas should be taken in 2 stages because they are crossing 100 sutras. If any pada is crossing 100 sutras, we should take it in 2 stages. And we should do it in 2 instances. You will get time to by heart these sutras. So the question that all of you will be having is, this is quite going very fast. The third pada, by the time we are realizing that we are practicing the first pada sutra, already we are in third pada. All these questions will be there in our minds. But when we will give sufficient time for you to practice and come for the test. That we will assure you. And we will also please make use of the audio, Ashtadhyayi audio. I was seeing Sampurnam Mami and somebody struggling at the end even to read the sutra properly. I am not blaming them. I would request you to play the audio and listen. Play the Nagendra Pavan's audio and listen to the audio. That audio, if you keep on listening 1 or 2 times, there is no chance you will make a mistake. So please listen to that audio and practice using the audio. Buy the audio from our customer care team. Ask them to send you the audio. Buy the audio. That audio product should be there with all of you. So please buy the audio and practice using the audio. So that is the best way to practice. Many times you may have a doubt how to pronounce this, how this is being told. Listen to the audio. In the website itself, it is there in the ashtadhyayi.com website. So one by one you have to hear. If you want the whole thing, there is some that also you can practice. So use the audio and practice. That is what audio is put in ashtadhyayi.com is Vyoma's audio only. What Vyoma has done, that only Nilesh Bodas Mahodaya has put there. Taking our permission, he has put the audio there. So you can use the audio in the website. That is same as the audio of Vyoma. So this is what I would request everybody to practice using the audio. That is one of the easiest method to practice. And there will be time because we will be doing after this, we will be doing one Amarakosha. Before we start the 4th Adhyaya, we will be doing an Amarakosha class. Amarakosha one Varga will be doing. We will follow the same pattern, Tuesday, Wednesday, Thursday pattern. Monday, Friday, classes will not be there. The same pattern for Amarakosha also will follow, but it will be slightly, until we finish the Varga, we will take Amarakosha also like that. So I think the team and the way we are studying, all of this is getting settled by God's grace. So let Bhagavan give us the Shakti to continue this till the 8th chapter and finish Ashtadhyayi and Amarakosha till whatever extent is possible. It is purely dependent on Bhagavan and its Shakti. See, even if you can't by heart or if you can't give the test, it is okay. If you give Parayanam, it is okay. If you can memorize, it is okay. But please do come to the class, listen and experience the beauty of Sanskritam. This kind of Ashtadhyayi and Amarakosha in no university also it is not there. University syllabus also they teach privately, they will teach. So kindly, but this is the basis for everything. All of you know that. I'm happy that everybody is coming with Shraddha. Kindly come at 5 o'clock only, all of you log in. Don't assume that one day practice will be going on, I can come late. One day, okay, one day Vyoma Venkat Mahodaya is going to teach first, therefore I will attend first part and I will log out after the second part. So don't do all those things because this entire thing is a yajna. It is an yajna, and once you join this yajna, everybody who are there with you, who are telling with you are all bhaktas. They are all your fellow colleagues, are your bhaktas. We have to listen to them. Slowly they will also pick up. You will pick up, they will pick up. Everybody in this satsanga will pick up everything. By Panini's grace, we will all pick up everything. It is for your own benefit. You should listen. More you listen to others chanting, you will by heart the sutras fast. It is more by, actually not by my teaching you are learning. It is by you are learning by your practice and what others are telling.
when Amogha makes them repeat, no, that is when you are learning. When you repeat, when you try, and when others repeat and you are hearing, that is when you are actually learning. So I think all of you know all these things. I just wanted to tell this to stress the importance of the whole learning process. Dhanyavadaha. Loka samastat sukhino bhavantu. Ram Ram Ram. Namaste Mahodaya. धन्यवादः महोदय. राम राम Mahodaya. राम राम, धन्यवादः. राम राम.